वासुदेव उवाच ततः स प्रयतो भूत्वा मम तात युधिष्ठिर கிட்ட சொல்றார். प्राञ्जलिः प्राह विप्रर्षिर्नाम संग्रहमादितः उपमन्युरुवाच ब्रह्म प्रोक्तैर्ऋषिप्रोक्तैर्वेद वेदाङ्गसम्भवैः सर्वलोकेषु विख्यातं स्तुत्यं स्तोष्यामि नामभिः महद्भिर्विहितैः सत्यैः सिद्धैः सर्वार्थसाधकैः ऋषिणा तण्डिना भक्त्या कृतैर्वेदकृतात्मना यतोक्तैः साधु विख्यातैर्मुनिभिस्तत्त्वदर्शिभिः प्रवरं प्रथमं स्वर्ग्यं सर्वभूतहितं शुभं सुतैः सर्वत्र जगति ब्रह्मलोकावतारितैः सत्यैस्तत्परमं ब्रह्म ब्रह्म प्रोक्तैः सनातनं वक्ष्ये यदुकुलश्रेष्ठ शृणुष्वावहितो मम वरयैनं भवं देवं भक्तस्वं परमेश्वरं तेन तेषावयिष्यामि यत्तद् ब्रह्म सनातनं न शक्यं विस्तरात् कृष्णं वक्तुं शर्वस्य केनचित् युक्तेनापि विभूतीनाम् अपि वर्षशतैरपि यस्यादिर्मध्यमान्तानि गम्यन्तेन सुरैरपि कस्तस्य शक्नुयाद्वक्तुं गुणान् कास्नेन माधव किन्तु देवस्य महतः संक्षिप्तार्थपदाक्षरम्